இந்த ஆண்டு எங்களுடைய எண்ணப்படியும் ஈசனுடைய உத்தரவுப்படியும் ஐயப்பனுடைய அருள்படியும் படிப்படியாய் ஏறி வந்த ஐயப்பமார்கள் இந்த இடத்திலே அமர்ந்து அவருக்கான அர்ச்சனைகளை சொல்லி விளக்கிலே ஆவாகித்து இருக்கக்கூடிய இந்த ஐயப்பன் மண்டபத்திலே எல்லோரும் அவரவர்கள் இருக்கையில் வந்து அமர்ந்து கொண்டு அந்த மந்திரங்களை உள்வாங்கி அதற்கு ஏற்றாற் போல உங்களுக்கு எதிரிலே இருக்கும் விபூதியிலிருந்து ஒரு துளி இன்னொரு தட்டு வைத்திருக்கும். அந்த தட்டிலே இதிலிருந்து அதில் இட்டு அர்ச்சனைகளை துவக்கப் போகிறீர்கள். எனவே அவரவர்கள் இருக்கையில் வந்து எல்லோரும் அமர்ந்து கொள்ளுங்கள். இப்பொழுது பூஜை ஆரம்பமாக போகிறது. அந்த பூஜையிலே கலந்து கொள்ளுவதில் உங்களுக்கு ஐயப்பன் அருள் பரிபூரணமாக இருக்கிறது என்பதாக நீங்கள் உணர்ந்து செயல்படுவீர்கள் என்று நினைக்கிறேன். சுவாமியே சரணம் ஐயப்பா. கன்னிமூல மகாகணபதி பகவானே, योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति। विघ्नेश्वराय नमः। वेदोक्त மந்திரபுஷ்பாஞ்சலிம் சமர்ப்பயாமி. கையில் வச்சுக்கோ. வக்ரதுண்ட மகாகாயா சூரியகோட்டி சமப்பிரபா நிர்விக்னம் குருமே தேவ சர்வகாரியேஷு சர்வதா சுமுகஷ்ட. ॐ भद्रं दधातु। ॐ शान्ति शान्ति शान्तिः। भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। अथ गणपत्यथर्वशीर्षं व्याख्यास्यामः। ॐ लं नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव सर्वं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि, सत्यं वच्मि, अवत्वं माम्, अववक्तारम्, अवश्रोतारम्, अवदातारम्, अवधातारम्, अवानोजानमवशिष्यम्, अवपश्चात्तात्, अवपुरस्तात्, अवोत्तरात्तात्, अवदक्षिणात्तात्, अवचोर्ध्वात्तात्, अवाधरात्तात्, सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा ब्रह्म भूर्भुवस्सुवरो गणादीं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् ककारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् सगंहिता सन्धिः सैषा गणेशविद्या गणकर्षिः निचगायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। भवस्वरोम अस्मिन् अलंकृत चित्रपटे महात्रिपुर सुंदरी अंबा समेत श्री चंद्रमौलीश्वर स्वामिनं ध्यायामि आवाहयामि। ओम विष्णोर्नुकं वीर्याणि प्रबोधय पार्थिवानि प्रियास्कभाय दुत्तरं ददास्तं चक्रमान् मंडलेषु च पूर्णपुष्कलांबा समेत हरिहरपुत्र स्वामिनं ध्यायामि। स्वामी शरणमय्यप्पा हरिहर सुतने शरण கல்னிமூல கணபதி பகவானே எங்கள் குலதெய்வமே என் குருநாதனே இருமேழி வாழும் சாஸ்தாவே பொன்னம்பல வாசனே சங்கடம் தீர்ப்பவனே சஞ்சலம் அழிப்பவனே ஒப்பில்லா மாணிக்கமே ஔஷதமூர்த்தியே சுவாமியே சுவாமியே. ஓம் லம்போதராய நமः ஓம் சூர்பகர்ணாய நமः ஓம் ஹரயே நமः ஓம் பிரம்மவிதுத்தமாய நமः ஓம் காலாய நமः ஓம் கிரகபதயே நமः ஓம் காமினே நமः ஓம் சோமசூர்யாக்னிலோச்சனாய நமः ஓம் பாஷாங்குஷதராய நமः ஓம் சண்டாய நமः ஓம் குணாதீதாய நமः ஓம் நிரஞ்சனாய நமः ஓம் அகல்மிஷா பிரியாய நமः ஓம் வீதபயாய நமः ஓம் கதினே நமः ஓம் சக்ரிணே நமः. ஓம் ஆஸ்யாம கோமல விஷாலதனம் விசித்திரவாசோபசானமருணோத்பலதாமஹஸ்தம் உத்துங்கரத்னமகுடம் குடிலாக்ரகேஷம் சாஸ்தாரமிட்டவரதம் சரணம் பிரபத்யே சுவாமியே. ஹரிஹர சுதனே கற்பூர ஜோதியே. शरणमय्यप्पा. रुद्राय नमः महातेजसे नमः ओम शिवकार्यधुरंधराय नमः ओम शिवप्रदाय नमः ओम। शिवज्ञानिने नमः। ॐ शैवधर्माय नमः। ॐ शङ्खधारिणे नमः। ॐ सुराध्यक्षाय नमः। ॐ चन्द्रमौलये नमः। ॐ सुरोत्तमाय नमः। ॐ कामेशाय नमः। ॐ कामतेजस्विने नमः। ॐ कामादिफलसंयुताय नमः। ॐ कल्याणाय नमः। ॐ कोमलाङ्गाय नमः। ॐ कल्याणफलदायकाय नमः। ॐ करुणाब्धये नमः। ॐ कर्मदक्षकाय नमः। ॐ करुणासागराय नमः। ॐ जगत्प्रियाय नमः। ॐ जगद्रक्षाय नमः। जगदानन्ददायकाय नमः। जयादिशक्तिसंदेव्याय नमः। ॐ जनाह्लादाय नमः। ॐ जिगीषुकाय नमः। ॐ जितेन्द्रियाय नमः। ॐ जितक्रोधाय नमः। ॐ जितदेवारिसङ्गकाय नमः। ॐ जैमिन्यादिसङ्गाय नमः। ॐ जरामरणनाशकाय नमः। ॐ जनार्दनसुताय नमः। ॐ ज्येष्ठाय नमः। ॐ ज्येष्ठादिगणसेविताय नमः। ॐ जन्महीनाय नमः। ॐ जितामित्राय नमः। ॐ जनम पाशपालाय नमः। ॐ महौषधे नमः। ॐ सुरोत्रियाय नमः। ॐ शोभमानाय नमः। ॐ सवित्रे नमः। ॐ सर्वदेशिकाय नमः। ॐ चन्द्रहासाय नमः। ॐ समाय नमः। ॐ शक्ताय नमः। ॐ शशिभासाय नमः। ॐ समाधिकाय नमः। ॐ सुदन्ताय नमः। ॐ सुखबोलकाय नमः। ॐ षट्वर्णाय नमः। ॐ सम्पदोदिपाय नमः। ॐ करलाय नमः। ॐ कालकण्ठाय नमः। ॐ गोनेत्रे नमः। ॐ गोमुखप्रभवे नमः। ॐ कौशिकाय नमः। ॐ कालदेवाय नमः। ॐ क्रोचकाय नमः। ॐ क्रौञ्चभेदकाय नमः। ॐ कार्यकराय नमः। ॐ कृपालवे नमः। ॐ करवीरकरोरुहाय नमः। ॐ गन्धर्वदर्भहारिणे नमः। ॐ कामदात्रे नमः। ॐ कपालकाय नमः। ॐ कैलासवासाय नमः। ॐ वरदाय नमः। ॐ विरोचनाय नमः। ॐ विभावसवे नमः। ॐ बभ्रुवाहाय नमः। ॐ बलाध्यक्षाय नमः। ॐ मणामणिविभूषणाय नमः। ॐ सुन्दराय नमः। ॐ सुमुखाय नमः। ॐ स्वच्छाय नमः। ॐ सभासदे नमः। ॐ सभाकराय नमः। ॐ सरानुवृद्धाय नमः। ॐ सङ्काप्ताय नमः। ॐ शरणागतबालकाय नमः। ॐ दीक्षदंशाय नमः। ॐ दीर्घजिह्वाय नमः। ॐ पिङ्गलाक्षाय नमः। ॐ पिशाचग्ने नमः। ॐ अवेद्याय नमः। ॐ अङ्गदाज्ञाय नमः। ॐ भोजपालाय नमः। ॐ भूपते नमः। ॐ कृत्रनाथाय नमः। ॐ अविशव्याय नमः। ॐ दिग्देहाय नमः। ॐ दैन्यदायकाय नमः। ॐ पटवापूरितमुखाय नमः। ॐ व्यापकाय नमः। ॐ विषमोचकाय नमः। ॐ हसन्ताय नमः। ॐ समरकृत्याय नमः। ॐ पुङ्गवाय नमः। ॐ पङ्कजासनाय नमः। ॐ विश्वदर्भाय नमः। ॐ निश्चिताज्ञाय नमः। ॐ नागाभरणभूषिताय नमः। ॐ वरदाय नमः। ॐ भैरवाहाराय नमः। ॐ वरणाय नमः। ॐ वामनक्रियाय नमः। ॐ सिंहास्याय नमः। ॐ सिंहरूपाय नमः। ॐ सेनापतये नमः। ॐ सकारकाय नमः। ॐ सनातनाय नमः। ॐ सिद्धर्थे नमः। ॐ सिद्धधर्मपरायणाय नमः। ॐ आदित्यरूपाय नमः। ॐ आमदग्नाय नमः। ॐ अमृताम्बोधिवासभुवे नमः। ॐ युवराजाय नमः। ॐ योगिवर्याय नमः। ॐ उषस्तेजसे नमः। ॐ मुडुप्रभाय नमः। ॐ देवादिदेवाय नमः। ॐ दैवज्ञाय नमः। ॐ दाम्रोष्टाय नमः। ॐ ताम्रलोचनाय नमः। ॐ पिङ्गलाक्षाय नमः। ॐ पिञ्जचूडाय नमः। ॐ मणामणिविभूषिताय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ भोगाय नमः। ॐ मोहानन्दकराय नमः। ॐ अभयाय नमः। ॐ पञ्चहस्तेन सम्पूज्याय नमः। ॐ पञ्चबाणेन सेविताय नमः। ॐ भवाय नमः। ॐ सर्वाय नमः। ॐ भानुमयाय नमः। ॐ राजापत्यस्वरूपाय नमः। ॐ सच्चन्दाय नमः। ॐ सन्तशास्त्रज्ञाय नमः। ॐ दान्दाय नमः। ॐ देवमनुप्रभवे नमः। ॐ दशभुजे नमः। ॐ दलाध्यक्षाय नमः। ॐ दानवानां विनाशनाय नमः। ॐ सहस्राक्षाय नमः। ॐ सर्वनिष्पन्नाय नमः। ॐ शतानन्दसमागमाय नमः। ॐ सदानन्दाय नमः। ॐ समागमाय नमः। ॐ गरुडाद्रिवासाय नमः। नमस्कार बलप्रदाय नमः। ॐ भक्तारि पञ्चदादायिने नमः। ॐ सज्जीकृत सरायुधाय नमः। ॐ अभयङ्कर मन्त्रज्ञाय नमः। ॐ गुब्जिका मन्त्रविग्रहाय नमः। ॐ धूम्रासत्राय नमः। ॐ उग्रतेजस्विने नमः। ॐ दशकण्ठ विनाशनाय नमः। ॐ आसुकायुध हस्ताब्जाय नमः। ॐ गदायुध कराम्बुजाय नमः। ॐ पासायुध सुबाणये नमः। ॐ कपालायुध सद्भुजाय नमः। ॐ सहस्रमूर्तवदनाय नमः। ॐ सहस्रदिव्यलोचनाय नमः। ॐ नानाहेति धनुष्पाणये नमः। ओम नानास्ति भूषणप्रियाय नमः। ओम आस्यामकोमलतनवे नमः। ओम आरक्ताबाङ्गलोचनाय नमः। ओम द्वादशाहकृतिप्रीताय नमः। ओम पौण्डरीकबलप्रदाय नमः। ओम अत्तोर्मयाय कृतमयाय नमः। ओम शयनादिबलप्रदाय नमः। ओम पशुबन्धबलदात्रे नमः। ओम वाजपेयात्मदैवताय नमः। ओम आब्रह्मकीटजननावनात्मने नमः। ओम सम्बकप्रियाय नमः। ओम पशुवासविभागज्ञाय नमः। ओम पतिज्ञानप्रदायकाय नमः। ओम कल्पेश्वराय नमः। ओम कल्पवर्याय नमः। ओम जातवेदप्रभाकराय नमः। ओम कुम्भीश्वराय नमः। ओम कुम्भबाणये नमः। ओम कुङ्कुमाङ्कितललाटकाय नमः। ओम शिलेत्रपत्रसङ्गासाय नमः। ओम सिंहवक्त्रप्रमर्दनाय नमः। ओम कोकिलध्वनिदाकर्णिने नमः। ओम कालनाचन तत्पराय नमः। ओम नैयायिकमदग्नाय नमः। ओम बौद्धसङ्घविनाशनाय नमः। ओम हेमाब्जादृतबाणये नमः। ओम होमसन्तुष्टमानसाय नमः। ओम पितृयज्ञस्य बलदाय नमः। ओम पिदेवजनरक्षकाय नमः। ओम पदादिकर्मनिरताय नमः। ओम विषदाज्यप्रदायकाय नमः। ओम महासुरवधोद्युक्ताय नमः। ओम स्वास्त्रप्रत्यस्त्रवर्षकाय नमः। ओम महावर्षतिरोधनाय नमः। ओम नागाग्रकराम्बुजाय नमः। ओम नमः स्वाहा वषट् स्रौषट् पल्लव प्रतिपादकाय नमः। ओम अहीरसदुसग्रीवाय नमः। ओम अहीरसदुसस्तवाय नमः। ओम तन्द्रीवादनहस्ताग्राय नमः। ओम सङ्गीतप्रियमानसाय नमः। ओम चिदं समुकुरावाचाय नमः। ओम मणिगूढात्रिसञ्चाराय नमः। ओम लीलासञ्चारधनुकाय नमः। ओम लिङ्गशास्त्रप्रवर्धकाय नमः। ओम राहेन्द्युद्युति सम्पन्नाय नमः। ओम यागकर्मबलप्रदाय नमः। ओम मैनाकगिरिसञ्चारिणे नमः। ओम मधुवंशविनाशनाय नमः। ओम तालकण्ठपुरावासाय नमः। ओम दमालनिभवत्तेजसे नमः। ओम भवस्य देवस्य सुधाय नमः। ओम सर्वस्य देवस्य सुधाय नमः। ओम ईशानस्य देवस्य सुधाय नमः। ओम पशुपतेर्देवस्य सुधाय नमः। ओम रुद्रस्य देवस्य सुधाय नमः। ओम उग्रस्य देवस्य सुधाय नमः। ओम भीमस्य देवस्य सुधाय नमः। ओम महदेवस्य सुधाय नमः। ओम श्री पूर्णा पुष्कलाम्बासमेत हरिमुत्तस्वामिने नमः। सहस्रनामावलि पुष्पाञ्जलिं समर्पयामि। அது नमः। ओम जगत्प्रियाय नमः। ओम जगद्रक्षाय नमः। ओम जगदानन्ददायकाय नमः। ओम जयादिशक्तिसंसेव्याय नमः। ओम जनाह्लादाय नमः। ओम जिगीषुकाय नमः। ओम जितेन्द्रियाय नमः। ओम जितक्रोधाय नमः। ओम जितदेवारि संघकाय नमः। ओम जैमिन्याद्रि संसेव्याय नमः। ओम जरामरणनाशकाय नमः। ओम जनार्दनसुताय नमः। ओम ज्येष्ठाय नमः। ओम ज्येष्ठादिगणसेविताय नमः। ओम जन्महीनाय नमः। ओम जितामित्राय नमः। ओम जनकेनाभिपूजिताय नमः। ओम परमेष्ठिने नमः। ओम पशुपतये नमः।